ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे वयं यद्यत् पठितवन्तः तत् सकृत् स्मरामः। समासप्रकरणे वयं स्मः। तत्रापि द्वन्द्वसमासप्रकरणे वयं स्मः। द्वन्द्वसमासप्रकरणस्य 17 पाठः गतपाठः प्रवृत्तः। तत्र अस्माभिः सूत्रद्वयं पठितम्। इद्वृद्धौ इति वृद्धिमति उत्तरपदे अग्नेः इदादेशः स्यात् देवताद्वन्द्वे इति। तत्र आग्निमारुतं कर्म आग्निवारुणं कर्म इति उदाहरणद्वयम् अस्माभिः पठितम्। तत्र देवताद्वन्द्वे च इत्यनेन सूत्रेण अस्माभिः उभयपदवृद्धिविधानमपि दृष्टम्। सैद्धान्तिकाः अपि केचन विचाराः तत्र कृताः। ततश्च वार्तिकम् एकं पठितं तत्सूत्रान्तर्गतत्वेन विष्णु न इति। नाम देवताद्वन्द्वे गम्यमाने विष्णुशब्दः उत्तरपदत्वेन यदा प्रयुज्यते तदा तत्र इदादेशः न भवति। अतः तस्य आज्ञा वैष्णवम् इति प्रयोगः अस्माभिः दृष्टः इति एतावान् विषयः गतपाठे अस्माभिः पठितः। इदानीं 17 पाठः अस्य प्रकरणस्य आरभ्यते। तत्र अस्माभिः अग्रिमं सूत्रं पठ्यते। तत्र अग्रिमं सूत्रं भवति दिवो द्यावा इति। तत्र दिवः इति षष्ठीविभक्तेः एकवचनं भवति। द्यावा इति प्रथमाविभक्तेः एकवचनं भवति। देवताद्वन्द्वे च इत्यतः देवताद्वन्द्वे इत्यनुवर्तते। अलुगुत्तरपदे इत्यस्य अधिकारः वर्तते। व्याख्याता कथयति शेषपूरणेन सूत्रं व्याचष्टे इति। सूत्रे अपेक्षितमेव अर्थम् उक्त्वा सूत्रस्य व्याख्यानं करोति इति कथयति। देवताद्वन्द्व इति मूले पश्यन्तु। देवताद्वन्द्वे उत्तरपदे खलु। नाम देवतावाचकानां शब्दानां द्वन्द्वः स्यात्। तत्र उत्तरपदे परतः दिव इत्यस्य स्थाने द्यावा इति आदेशः भवति इति सूत्रस्य अर्थः खलु। देवताद्वन्द्वे उत्तरपदे परतः दिव इति एतस्य द्यावा इति अयम् आदेशः भवति। साक्षात् उदाहरणं प्रस्तौति। द्यावा भूमि इति। तत्र लौकिकविग्रहः क्रियते एवं द्यौश्च भूमिश्च इत्येवम्। अलौकिकविग्रहे तत्र स्थितिः भवति दिवसु भूमिसु एवं खलु। द्यौः इति दिव इति शब्दस्य प्रथमाविभक्तेः एकवचनं भवति। अतः दिवसु भूमिसु इति तत्र अलौकिकविग्रहः क्रियते। चार्थे द्वन्द्वः इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक्। अत्र
दिवोद्यावा इत्यनेन सूत्रेण उत्तरपदे परतः देवताद्वन्द्वः वर्तते। अत्र द्यौः काचित् देवता, भूमिः अपि काचित् देवता वेदे संकीर्तिता। अतः उत्तरपदे परतः दिव इत्यस्य स्थाने द्यावा इति आदेशः भवति। अतः द्यावा भूमि इतरेतरयोगद्वन्द्वे द्यावा भूमि प्रथमाविभक्तेः द्विवचने द्यावा भूमि इति प्रयोगः भवति। समीचीनम्। उदाहरणान्तरं दत्तम्। द्यावा क्षामा इति। क्षामा इति पृथिव्याः एव नामान्तरम् अस्ति। तत्रापि कथं विग्रहः चेत् द्यौः च क्षामा च। अलौकिक विग्रह दिव सु क्षामा सु। तत्र चार्थे द्वन्द्वः समासः प्रातिसंज्ञासु लुक् दिव क्षामा इत्यवस्थायां दिवोद्यावा इत्यनेन दिव इति शब्दस्य स्थाने द्यावादेशः। अतः द्यावा क्षामा इति प्रयोगः भवति। समीचीनम्। इति उदाहरणद्वयं प्रस्तुत्य अग्रे कञ्चन विचारं करोति व्याख्याता। किं कथयति चेत् द्यावा क्षामा रुक्मो अन्तर्विभाति इति ऋचि पठितमिदं। नाम वेदमन्त्रः एवं रीत्या वेदमन्त्रांशः कश्चन ऋग्वेदे इत्थं पठ्यते। द्यावा क्षामा रुक्मो अन्तर्विभाति इति ऋग्वेदमन्त्रस्य भागः अयं कश्चन। एवं खलु। तत्र कथयति अग्रे द्यावा पृथिव्योः इत्यर्थः। द्यावा क्षामा इति यत् श्रूयते खलु, तत्र द्यावा पृथिव्योः इति अर्थः वर्तते तस्य पदस्य। कथयति अग्रे द्यौश्च क्षामाश्च इति विग्रहः। क्षामा शब्दः भूमिपर्यायः वेदे, वेदे तस्य भूमिः इति अर्थः स्वीक्रियते। कस्य? क्षामा इत्यस्य। तत्र द्वन्द्वे दिवः द्यावादेशः इति विषयः अस्माभिः पठितः। पूर्वं किम् उक्तवान्? द्यावा क्षामा इत्यस्य अर्थं किम् उक्तवान् अग्रे पश्यन्तु। द्यावा पृथिव्योः इति उपरि व्याख्याता प्रथमायाम् अस्य पृष्ठस्य प्रथमायां पङ्क्तौ पश्यन्तु। द्यावा पृथिव्योः इत्यर्थः नाम ऋग्वेदस्य मन्त्रे द्यावा क्षामा इति इत्यत्र षष्ठीविभक्तिः वर्तते। षष्ठीविभक्तेः द्विवचनं तत्र वर्तते। द्यावा क्षामा इत्यत्र षष्ठी द्विवचनान्तत्वं तस्य वर्तते। अतः कथयति अग्रे षष्ठ्यास्तु नाम द्यावा क्षामा इत्यत्र या षष्ठी वर्तते तस्यास्तु सुपां सुरुपूर्वसवर्णाच्छया डाड्याजालः इत्यनेन डादेशः। षष्ठ्याः स्थाने डा इति आदेशः भवति। डा इत्यस्य आ इति अवशिष्यते। सवर्णदीर्घं विधाय द्यावा क्षामा इत्येव लभ्यते। वस्तुतः तत्र षष्ठी अस्ति। एवं खलु। अग्रे कथयति देवताद्वन्द्वे च इति पूर्वोत्तरपदयोः प्रकृतिस्वरः इति वेदभाष्ये स्पष्टम्। तत्र डादेशे सति डादेशः कर्तव्यः। तदा प्रयोजनं किम् इति चेत् देवताद्वन्द्वे च इति पूर्वोत्तरपदयोः प्रकृतिस्वरः यथा स्यात् इति वेदभाष्ये भाष्यकारादिभिः तत्र वर्ण्यते एष विषयः। अतः ऋग्वेदे व्यवहृतस्य प्रयोगस्य विषये कञ्चन विशेषम् अत्र कथितवान् व्याख्याता। समीचीनम्। एतावानेव विषयः अस्मिन् सूत्रे अन्तर्भवति। अग्रे कथयति दिवसश्च अग्रिमं सूत्रं वर्तते दिवसश्च पृथिव्याम् इति। दिवसश्च पृथिव्याम् इति सूत्रस्य पदच्छेदं पश्यामः। दिवसः इति प्रथमा विभक्तेः एकवचनं च इति अव्ययपदम्
पृथिव्याम् इति सप्तम्यन्तं पदम् दिवो द्यावा इति अनुवर्तते समग्रमपि देवताद्वन्द्वे च इत्यतः देवताद्वन्द्वे इत्यनुवर्तते उत्तरपदे इत्यस्य अधिकारः अस्ति एव समीचीनम् किं कथयति व्याख्याता चेत् दिव इत्येवेति नाम सूत्रार्थे प्रविशति दिव इत्येव नाम दिवः इति अनुवर्तते एव इत्यर्थः कुतः दिवो द्यावा इति समग्रं सूत्रमपि अनुवर्तते एव इत्यर्थः स्वरितत्वाद् इति भावः तस्य स्वरितत्वं वर्तते स्वरितानां तत्र अनुवर्तनं भवति इति चिह्नेन पूर्वं स्वरितचिह्नेन ज्ञायते स्म अधुना तु सा व्यवस्था नास्ति अधुना तु व्याख्यानादेव तत्र स्वरितत्वम् अनुदात्तत्वम् उदात्तत्वं वा ज्ञातव्यं भवति एवं खलु कथयति तर्हि चकारो व्यर्थः इत्यतः चादिति नाम चकारः किमर्थम् चेत् व्यर्थः न तत्र चा द्यावा नाम सूत्रे पठितेन च इत्यनेन द्यावा इत्यस्यापि तत्र ग्रहणं क्रियते तथा च सूत्रार्थः इत्थं भवति कथं भवति व्याख्याता तत् कथयन्नस्ति दिवशब्दस्य दिवसादेशः द्यावादेशश्च स्यात् पृथिवी शब्दे उत्तरपदे परे देवता द्वन्द्वे इत्यर्थः समीचीनं दिव शब्दस्य दिवसादेशः भवति अर्थात् दिवस् इति सकारान्तः आदेशः दिवसादेशः द्यावादेशश्च अपि च पक्षे द्यावादेशोऽपि भवति स्यात् कदा पृथ्वीशब्दे उत्तरपदे यदा पृथ्वीशब्दः उत्तरपदत्वेन भवति अपि च यदा देवताद्वन्द्वप्रसङ्गः एव भवति तदा समीचीनम् अपि च देवताद्वन्द्वे च इतीमानि सूत्राणि बहूनि सन्ति अष्टाध्याय्याम् इति भवन्तः अवधानं कुर्वन्तु देवताद्वन्द्वे च इति एकं सूत्रम् अस्माभिः अत्रैव प्रकरणे पठितम् आनङ् विधायकम् पुनः देवताद्वन्द्वे च इति गतपाठे उभयपदवृद्धिविधायकं सूत्रं पठितम् इदानीमेव गतसूत्रे अस्माभिः देवताद्वन्द्वे च इति पूर्वपदयोः प्रकृतिस्वरः इति वेदभाष्ये स्पष्टमिति पङ्क्तौ देवताद्वन्द्वे च इत्यनेन पूर्वोत्तरपदयोः प्रकृतिस्वरः अपि क्रियते स्वरप्रकरणे अपि इदं सूत्रं पठितम् बहुलं छन्दति देवताद्वन्द्वे च इत्यादीनि सूत्राणि तत्र अनुवृत्तिवशात् विशिष्टं सूत्रार्थं भिन्नं च सूत्रार्थं भजन्ते भवतु आम् तर्हि सूत्रार्थः ज्ञातः मूले सूत्रार्थः न कृतः व्याख्यात्रा स्पष्टीकृतः स्फुटीकृतः कथयति दिवस्पृथिव्याः एवं खलु इत्यत्र सकारात् अकारस्य श्रवणात् दिवसादेशस्य सकारान्तत्वावश्यं भावात् आदेशे सकारात् अकारोच्चारणस्य किं प्रयोजनम् इत्यतः पश्यन्तु अग्रे अस्माभिः अभिप्रायः एषः अस्ति पङ्क्तेः अग्रे अस्माभिः अस्यैव सूत्रस्य द्यावा पृथिव्यौ अथवा दिवस्पृथिव्यौ इत्यत्र वस्तुतः यथा एतेन पङ्क्तिः आरब्धः दिवस्पृथिव्यौ इत्यत्र दिवस्पृथिव्यौ इत्येव अस्ति दिवस्पृथिव्याः इति नास्ति कुतः पश्यन्तु दिवस्पृथिव्यौ इत्यत्र व्याख्यातुः पङ्क्तौ वदन्नस्मि तत्र अवधानं कुर्वन्तु दिवस्पृथिव्यौ इत्यत्र आवादेशः दिवस्पृथिव्यौ इत्यत्र इति अस्ति खलु दिवस्पृथिव्य आवादेशः यदा कृतः दिवस्पृथिव्याव इत्यत्र शाकल्यलोपः दिवस्पृथिव्या इत्यत्र तत्र शाकल्यलोपपूर्वकं सन्धिः अस्ति इति अवगच्छन्तु समीचीनम् अतः
दिवस पृथिव्यौ इति प्रयोगः यः साधयिष्यते अधुना तत्र कथयति तत्र इत्यत्र सकारात् अकारस्य अश्रवणात् प्रयोगः कः साधनीयः अस्ति दिवस पृथिव्यौ इति तत्र सकारात् परे अकारः श्रूयते वा न श्रूयते कथयति दिवसादेशस्य सकारान्तत्व अवश्यं भावात् अर्थात अत्र सकारः श्रूयते अतः दिवसादेशः यः अस्ति सः सकारान्तादेशः एव अपेक्षितः आदेशे यः आदेशः उच्यमानः वर्तते सूत्रे दिवस इति दिवसश्च इति तत्र दिवसः इति प्रथमान्तम् उक्तम् आदेशे सकारात् अकारोच्चारणस्य किं प्रयोजनं तर्हि तत्र सकारात् यः अकारः पठितः दिवसः इति दिवस इति आदेशः कः सकारान्तः एव अपेक्षितः परन्तु सूत्रे तथा न दृश्यते खलु सूत्रे तु दिवस इति अकारान्तस्य शब्दस्य प्रथमाविभक्तेः एकवचनं दृश्यते तत्र तर्हि यदा अकारान्तः आदेशः एव नास्ति तर्हि अकारान्तत्वेन सूत्रे प्रथमं पदम् आदेशभूतं यत् प्रथमं पदं पठितं दिवसः इति तत्र सकारात् अकारस्य किं प्रयोजनं सकारात् अकारोच्चारणस्य किं प्रयोजनम् इत्यतः तत्र प्रयोजनम् अस्ति विशिष्टं प्रयोजनम् अस्ति किम् अस्ति चेत् तद् कथयति किम् आदेशे अकारोच्चारणमिति मूले पश्यन्तु आदेशे अकारोच्चारणं सकारस्य ऋत्वं मा भूत् इत्येतदर्थम् नाम यः आदेशः अत्र करिष्यते दिवस इति सकारान्तः तस्य सकारस्य ससजुषोरुः इत्यनेन ऋत्वं न स्यात् तदर्थं तत्र अकारोच्चारणं विशिष्य कृतम् कथयति सामर्थ्यात् नाम अकारोच्चारणस्य सामर्थ्यात् ससजुषोरुः इति ऋत्वं नेति भावः समीचीनम् अतः तत्र ऋत्वं न भवति क्व दिवस पृथिव्यौ अतः उदाहरणं पश्यन्तु द्यौश्च पृथ्वी च दिवस पृथिव्यौ द्यौश्च पृथ्वी च द्यावा पृथिव्यौ एकत्र दिवस आदेशः जातः वर्तते अपरत्र द्यावा इति आदेशः जातः वर्तते तर्हि दिवस इति आदेशः यत्र जातः वर्तते दिव इत्यस्य स्थाने तत्र सः सकारान्तः एव आदेशः भवति तस्य सकारः ततः ऋत्वं न प्राप्नोति ऋत्वं यदि प्राप्नुयात् तर्हि विसर्गत्वमपि प्राप्नुयात् तर्हि दिवस पृथिव्यौ इति प्रयोगः न स्यात् दिवः पृथिव्यौ इति प्रयोगः स्यात् परन्तु सः प्रयोगः तु नापेक्षितः प्रयोगः कः अपेक्षितः दिवस पृथिव्यौ इत्येव प्रयोगः अपेक्षितः एवं किल अतः तत्रोच्यते अत्र आदेश विधायके पदे दिवसः इत्यत्र अकारः यः उच्चारितः तस्य इदमेव प्रयोजनं नाम तस्य ऋत्वं न भवेत् इति यद्यपि आदेशः एवं सकारान्तः एव परन्तु अकारात् अकारोच्चारणम् अतिरिक्ततया यद् कृतं तद् ऋत्वबाधनाय अतिरिक्तं वचनं क्वचित् विशिष्टाय नियमाय क्रियते सूत्रकारेण अतः अत्र ऋत्वस्य अप्रवृत्तिः ज्ञापिता वर्तते आदेशे अकारपठनेन इत्यर्थः ऋषेः स्वकीया व्यवस्था सा अतः तस्य अभिप्रायः अस्माभिः भाष्यादिग्रन्थैः अवगन्तव्यः भवति एवं खलु तर्हि अग्रे कथयति इदानीम् अग्रिमः विचारः उदाहरणद्वयस्य सिद्धिः तु कृता ननु द्यावा चिदस्मै पृथिवी सन्तमेते इत्यत्र दिवशब्द पृथिवी शब्दयोः कथं द्वन्द्वः खलु कश्चन विचारः द्यावा चिदस्मै पृथिवी सन्तमेते इति वेदस्य मन्त्रांशः वर्तते समीचीनम् तत्र द्यावा इति पदम् एकत्र वर्तते पृथ्वी पदम् अपरत्र वर्तते द्यावा पृथ्वी इत्यनयोः मध्ये चिदस्मै इत्यस्य पदस्य व्यवधानम् इत्यनेन पदेन व्यवधानं कृतं वर्तते अतस्तेन व्यवधाने सति
तत्र कथं दिवशब्दस्य स्थाने द्यावा इति आदेशः जातः? यतः द्यावा इति आदेशस्तु देवताद्वन्द्वे गम्यमाने एव उक्तः वर्तते। दिवो द्यावा इत्यनेन वा दिवसश्च पृथिव्याम् इत्यनेन अत्र पृथ्वीशब्दे परतः एव। तर्हि अत्र पृथ्वीशब्दस्तु दिवशब्दात् परः नास्ति, चिदस्मै इत्यनेन मध्ये व्यवधानम् अस्ति, न च एतेन द्वन्द्वः अत्र ज्ञायते। अतः मन्त्रस्य अस्मिन् भागे कथं दिवशब्दस्य स्थाने द्यावादेशः केन च इति जिज्ञासायाम् अग्रे कथयति। आदौ तु उपस्थापयति, शङ्काम् उपस्थापयति। इत्यत्र दिवशब्द पृथिवीशब्दयोः कथं द्वन्द्वः? अत्र द्वन्द्वः एव कथं? यथा द्वन्द्वे सत्येव दिवस्थाने द्यावा इति आदेशः भवति। कथयति कथञ्च दिवो द्यावादेशः। यदि द्वन्द्वः एव नास्ति तर्हि पृथिवी इति उत्तरपदे परतः, पृथ्वी इति उत्तरपदाभावे उत्तरपदस्य परगत्वाभावे द्यावादेशोऽपि कथम्? अतः कथं तत्र द्यावा इति उपयुज्यते इति एवं खलु? तर्हि तत्र उच्यते उत्तरपदस्य चिदस्मै इत्यनेन तदेव आक्षिपन्नेव अस्ति। उत्तरपदस्य चिदस्मै इत्यनेन व्यवहितत्वात् इत्यतः नाम तेन व्यवधानम् अस्ति भोः, अतः कथं द्यावा इति आदेशः? समाधानं कथयति किम्? छन्दसि दृष्टानुविधिरिति मूले उक्तं। छन्दसि दृष्टानुविधिः द्यावा चिदस्मै पृथिवी दिवस्पृथिव्योररतिः इत्यत्र पदकाराः विसर्गं पठन्ति। अस्तु, पदकाराणां तु अग्रिमः विषयः। आदौ द्यावा चिदस्मै पृथ्वी इत्यत्र द्यावादेशविषये एव चर्चां समापयति, चर्चां कुर्वन् अस्ति आदौ। अग्रे भिन्नः विषयः वर्तते, दिवस्पृथिव्योः इति एषः भिन्नः विषयः अस्ति। तत्रैव बुद्धिं स्थापयन्तु। नाम कथं तर्हि द्यावा इति आदेशः? देवताद्वन्द्वः नास्ति, परे द्वन्द्वः नास्ति, यत् परे परतः पृथिवी इति पदं न लभ्यते, अपि च मध्ये व्यवधानम् अस्ति चिदस्मै इत्यनेन। अतः किं समाधानम् उक्तवान्? छन्दसि दृष्टानुवृद्धिरिति भाष्यवाक्यमेतत्। भाष्यस्य इदं वाक्यमस्ति। वेदे दृष्टानुसरणम् इत्यर्थः। वेदे यथा प्रयोगः दृष्टः तद्वत् तस्य अनुसरणम्। यथा किं कथयति? यथा दृष्टं तथा प्रक्रिया कल्पनीया इति भावः। तत्र परतः पृथ्वीशब्दः न लभ्यते चेदपि, मध्ये चिदस्मै इत्यनेन व्यवधानम् अस्ति चेदपि, तत्र दिव इत्यस्य स्थाने द्यावा इति आदेशः कथञ्चित् वा तत्र कर्तव्यः। सूत्रस्य योगविभागः कर्तव्यः वा, अथवा तत्र वेदस्य एव तत्र प्रयोगसामर्थ्यात्, वेदस्य प्रयोगसामर्थ्यादेव तस्य प्रयोगस्य अस्माभिः साधुत्वम् अथवा तत्र द्यावादेशादिविधानं वेदस्य स्वतः प्रामाण्यात् अस्माभिः तस्य प्रयोगस्य साधुत्वं स्वीकर्तव्यम्, अङ्गीकर्तव्यम्। तत्र भाष्यकारस्य अस्ति अनुज्ञा अस्माकं कृते किं वचनं? छन्दसि दृष्टानुविधिः। छन्दसि दृष्टानुविधिः नाम यथा प्रयोगाः दृष्टाः तदनुगुणम् अस्माकं तत्र विधयः तत्र प्रवर्तन्ते। तर्हि तत्र इदं न चिन्त्यते पृथ्वीशब्दः परतः अस्ति वा न वा, मध्ये तत्र व्यवधानम् अस्ति, अतः कथं तत्र द्यावादेशः अतः असाधुप्रयोगः इति वेदविषये वक्तुं न शक्यते। यतः वेदः नित्यः, अतः वेदे विद्यमानानां शब्दानाम् अस्माकं तत्शब्दानुसारमेव व्यवस्थापनं क्रियते। यथावत् तत्शब्द वेदशब्दराशेः अनुसारम् अस्माकं वेदव्यवस्था प्रवर्तते इति। अत्र अस्ति विशेषः। अग्रे कथयति पदकाराः इति मूले उक्तं किम्? दिवस्पृथिव्ययोः अतिः इत्यत्र पदकाराः विसर्गं पठन्ति। कथयति अग्रे दिवस्पृथिव्ययोः इत्यवग्रहे विसर्गं पठन्ति इत्यर्थः। नाम
इति अवग्रहे सति तत्र दिवः पृथिव्योः इति पठन्ति के पदकाराः। पदकाराः इत्यनेन पदपाठस्य आधुनिकत्वं सूचितम्। ते दिवस्पृथिव्योः इति न पठन्ति, ते दिवः पृथिव्योः इति पठन्ति। कथयति तथा च विसर्गपाठः प्रामादिकः इति सूचितम्। नाम विसर्गपाठः न कर्तव्यः। ते वेदमन्त्रस्य तत्र पदपाठसमये दिवस्पृथिव्योः इति अनुक्त्वा दिवः पृथिव्योः इति तत्र ऋत्वं कृत्वा विसर्गं पठन्ति इति तत्तु प्रामादिकम् इति। नाम सः विसर्गपाठः प्रामादिकः इति सूचितं केन उपरि मूलकारेण। अतः पदकाराणां सा व्यवस्था ऋषिसिद्धान्तविरुद्धा। पदकाराः आधुनिकाः वर्तन्ते, ते तु तेषां वेदवत् प्रामाण्यं न स्वीक्रियते। अतः तैः यदि तथा पठ्यते पदकाराः के नाम वेदभाष्यकाराः एव भवन्ति, तेषु केचन इति। अकारोच्चारणेन ऋत्वनिवृत्तेः उक्तत्वात् तत्र दिवसश्च पृथिव्याम् इत्यत्र अकारोच्चारणं कृतं वर्तते दिवस् इति आदेशात् परं। तत् अकारोच्चारणसामर्थ्यात् तत्र ऋत्वं न भवति। ऋत्वं न भवति चेत् विसर्गत्वमपि न भवति। अतः दिवस् पृथिव्योः इत्येव पदकारैरपि तत्र पाठः कर्तव्यः इति पदकारेभ्यः सूचनां यच्छन्नस्ति दीक्षितः। तेषां च खण्डनं कुर्वन्नस्ति। नेदं युज्यते। भवन्तः ऋषेः पाणिनेः ऊर्ध्वं न सन्ति के पदकाराः, ततः अधः एव सन्ति भवन्तः। अतः तथा न कर्तव्यं। दिवस् पृथिव्योः इत्येव पठनीयं, न तु दिवः पृथिव्योः इति विसर्गयुक्तः प्रयोगः तत्र पठनीयः। एवं खलु इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। समीचीनम्। अग्रिमं सूत्रं प्रविशामः। उषासोषसः। साक्षात् अग्रिममेव सूत्रं। तत्र उषासा इति प्रथमा विभक्तेः एकवचनमस्ति। उषसः इति षष्ठी विभक्तेः एकवचनम् अस्ति। तत्र देवताद्वन्द्वे च इत्यतः देवताद्वन्द्वे इत्यनुवर्तते। उत्तरपदे इत्यस्य अधिकारः अस्ति एव। अर्थः क्रियते। तत्र सूत्रस्य अर्थः कर्तव्यः वर्तते। व्याख्याता किं कथयति तत् पश्यामः। उषसः इति षष्ठी विभक्तेः एकवचनमस्ति। उषस् इति सकारान्तस्य शब्दस्य तदुक्तमेव। उषासूर्यमिति साक्षात् उदाहरणस्यैव चर्चां करोति। मूले सूत्रार्थं पश्यन्तु। उषस् शब्दस्य उषासा इति आदेशः भवति कदा देवताद्वन्द्वे गम्यमाने। अतः किं तत्र उक्तम् उषासा सूर्यम् इति उदाह्रियते। तर्हि तत्र उषाश्च सूर्यश्च इति विग्रहः समाहारद्वन्द्वः भवति। तत्र उषस् देवताद्वन्द्वः अत्र वर्तते इति कृत्वा उषस् इति शब्दस्य अलौकिकविग्रहः कथम् उषससु सूर्यसु चार्थद्वन्द्वः समाहारद्वन्द्वः तेन प्रातिपदिकसंज्ञा सुबलुक उषस् सूर्य इति आयाति। उषस् इत्यस्य शब्दस्य स्थाने प्रकृतसूत्रेण उषासा इत्यादेशः क्रियते। अथ उषासा सूर्य समाहारद्वन्द्वे सु अं पूर्वरूपम् उषासा सूर्यम् इति रूपं सिद्ध्यति इत्यर्थः। समीचीनम्। इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं प्रविशामः। अग्रे उच्यते मातरपितरावुदीचाम् इति सूत्रम्। तेन किं कथ्यते चेत् आदौ पदच्छेदं पश्यन्तु। मातरपितरौ प्रथमा विभक्तेः द्विवचनम् उदीचाम् इति षष्ठी विभक्तेः बहुवचनम्। तत्र साक्षात् उदाहरणमेव दत्तम् मूलकारेण मातरपितरौ। सूत्रार्थः उच्यते व्याख्यात्रा किं कथयति। उदीचां मते नाम उदीचः सन्ति ये आचार्याः
औदिच्यदेशाः औदिच्यदेशीयाः सन्ति ये आचार्याः तेषां मते मातृपितरौ इति भवति इत्यर्थः। कथयति अत्र मातृशब्दस्य अरङादेशः निपात्यते। तर्हि कथम् अत्र विग्रहः कथम् इति चेत् तत्र माता च पिता च इति लौकिकविग्रहः। अलौकिकविग्रहः मातृ सु पितृ सु समासः प्रातिसंज्ञा सुब्लुक् मातृपितृ इति। तत् इतः पूर्वं तु अस्माभिः तत्र आनङ्कृतो द्वन्द्वे इत्यनेन आनङादेशः पठितः, तत्र मातापितरौ इति साधितम्। परन्तु उदीचामाचार्याणां मते तत्र अनङ् इति न अरङ् इति आदेशः निपात्यते। अतः मातृ इत्यत्र रेफस्य ऋ वर्णस्य स्थाने अरङ् इति भवति। अरङः अर इति अवशिष्यते। अतः मातु अर मातर तत्र रेफस्य अकारसहितः आदेशः सः अकारान्तः आदेशः सः अरङ् इति। ङित् अपि च अकारान्तः, ङित्वात् अन्तावयवः, एवं खलु। अतः मातर पितृ द्विवचने मातर पितरौ इति उदाहरणं भवति। कथयति माता पितरौ इति नाम उदीचां किं पृच्छति। माता पितरौ नाम अरङाभावे नाम अरङादेशाभावे आनङ्कृतो द्वन्द्वे इत्यानङ् आनङः पक्षे तु माता पितरौ इति भवति। अतः मातरपितरौ इति अपि वक्तुं शक्नुमः। केषाम् उदीचामाचार्याणां मते मातापितरौ इत्यपि वक्तुं शक्नुमः आनङः पक्षे। उदीचाम् आचार्याणाम् अपेक्षा ये अन्ये आचार्याः सन्ति तेषां मते इत्यर्थः। अतः मातरपितरौ इत्यपि प्रयोगः सिद्ध्यति। वेदे तु पितरा मातरा इति भवति, तद् अग्रिमं सूत्रमस्ति। पितरा मातरा च छन्दसि इति तत् प्रायः वैदिकप्रकरणे एषः साधिष्यतसूत्रम्। अतः एतावत् पर्यन्तं तत्र एषा काचित् विशिष्टा व्यवस्था। उत्तरपदे परतः पूर्वपदस्य आनङ् वा तत्र इद्वा ईद्वा द्यावादेशो वा अरङादेशो वा एते विषयाः एतावत्पर्यन्तम् एतैः कतिपयैः सूत्रैः उक्ताः। इदानीं तत्र वयं द्वन्द्वे समासान्तप्रत्ययं पठिष्यामः। एतावता द्वन्द्वघटितसमासान्तप्रत्ययः न पठितः अस्माभिः। अतः एकं सूत्रं द्वन्द्वे समासान्तप्रत्ययविषये उच्यमानम् अस्ति पञ्चमाध्यायस्थम्। तत्र पञ्चमाध्यायस्य चतुर्थः पादः भवति। तत्रापि षडधिकशततमं सूत्रं भवति। सूत्रमेवं भवति द्वन्द्वाच्युदशहान्तात् समाहारे इति। सूत्रस्य पदच्छेदः अवलोकनीयः अस्ति। ततः अनुवृत्त्यादिकर्मं दृष्ट्वा अस्माभिः सूत्रार्थप्रपञ्चे प्रवेष्टव्यं वर्तते। एवं खलु। सूत्रे प्रथमं पदं वर्तते द्वन्द्वात्। पंचमी विभक्तेः एकवचनम् अस्ति खलु। चूदशहान्तात् इति अपि पंचमी विभक्तेः एकवचनमेव अस्ति। द्वितीयं पदं यद् वर्तते समीचीनम्। तथा समाहारे सप्तम्यन्तं पदं वर्तते। चूदशहान्तात् इत्यत्र अस्ति ज्ञातव्यः विग्रहः। कथं? च्युश्च चु चु इत्यनेन चवर्गः विवक्षितः। च्युश्च दश्च षश्च हश्च चूदशहम् खलु। दशः इत्यत्र सर्वत्रापि अकारः उच्चारणार्थः वर्तते।
द इति व्यञ्जनमेव तत्र ग्राह्यम्, ष ह एतानि सर्वाणि तत्र व्यञ्जनरूपाणि एव ग्राह्यानि। चु इत्यत्र चवर्गस्थानि व्यञ्जनानि ग्राह्यानि। कथयति चुदशहम् अन्ते यस्य तत् चुदशहान्तम् तस्मात् चुदशहान्तात् इति द्वन्द्वगर्भबहुव्रीहि समासः भवति। तत्र टच इत्यस्य अनुवर्तनं भवति। राजाः सखिभ्यश्टच टचः अनुवर्तनमस्ति। समासान्ताः इत्यस्य अधिकारः वर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्चेत् सर्वमपि अनुवर्तते। समीचीनं। किं कथयति व्याख्याता? कथयति समासान्ताधिकारस्थं तद्धिताधिकारस्थं चेदन् सूत्रम्। तत्तु अस्माभिः उक्तमेव, एतदधिकारद्वयमायाति। समीचीनम्। सूत्रार्थः टच् स्यादिति। पश्यन्तु, मूले पश्यन्तु सूत्रार्थं। चवर्गान्तात् दशहान्ताच्च, नाम चवर्गान्तात् दकारान्तात् षकारान्तात् हकारान्तात् च द्वन्द्वात् टच् स्यात् समाहारे। समाहारः एव अपेक्षितः। तथा सूत्रे समाहारे इति विशेषेण उक्तम्। नाम तादृशः द्वन्द्वसमासः स्यात्, समाहारद्वन्द्वसमासः स्यात्, यस्य अन्ते चवर्गस्थः कश्चन वर्णः स्यात्, अथवा यत् चवर्गान्तं स्यात्, अथवा दकारान्तं स्यात्, अथवा षकारान्तं स्यात्, अथवा हकारान्तं स्यात्। तादृशात् द्वन्द्वात् समाहारे तत्र टच् इति प्रत्ययः भवति। तर्हि क्रमेण एकैकम् उदाहरणं दास्यते। कथयति अग्रे टच् स्यात् इति व्याख्यातारं पश्यन्तु। राजाः सखिभ्यश्टच् इत्यतस्तदनुवृत्तेरिति भावः। ततः टच् अनुवर्तते इत्यर्थः। एवं खलु? तर्हि चवर्गात् टचः उदाहरणं कथयति किं? वाक्त्वचम्। वाक्च त्वक्च इत्युच्यते इति लौकिकविग्रहः। अलौकिकविग्रहः वाचसु त्वचसु चार्थद्वन्द्वः समासः प्रातिपदिकसंज्ञा खलु सुब्लुक्। ततः तत्र कुत्वं भवति। वाक् इति वाच् इति यद्वर्तते चकारस्य स्थाने ककारः आगच्छति। केन? चोह्कु इत्यनेन वा? सत्यं, चोह्कु इत्यनेन। एवं खलु? तत्र कथयते अग्रे कुत्वस्य असिद्धत्वात् चवर्गान्तत्वात् टच्। वाच् त्वच्, त्वच् इत्यस्य चकारस्यापि कुत्वं भवति। उभयोः चकारयोः कुत्वं भवति। वाच् इत्यत्र त्वच् इत्यत्र। परन्तु तर्हि कुत्वे सति तस्य टजन्तत्वं न स्यात् खलु? क्षन्तव्यः, चवर्गान्तत्वं न स्यात् खलु इति चेत् कथयति कुत्वस्य असिद्धत्वात् चवर्गान्तात् टच्। टचः दृष्टौ कुत्वम् असिद्धम्। अतः टचः दृष्टौ तत्र चकारान्तत्वमेव वर्तते वाक्त्वच् इत्यस्य शब्दस्य। अतः चकारान्तत्वमस्य चवर्गान्तत्वम् अस्ति। चवर्गान्तत्वमस्य चेत् समासान्तश्टच् भवति। अतः वाक्त्वच् वाक्त्वच सु अम् पूर्वरूपं वाक्त्वचम्, नाम वाचः त्वचश्च समाहारः वाक्त्वचम् इत्युच्यते। समीचीनम्। इदानीं त्वक्स्रजम् इति अग्रिमम् उदाहरणम्। तत्र त्वक्स्रजम्, स्रज इत्यत्र मूलशब्दः जकारान्तः खलु? सत्यं, जकारः चवर्गे अन्तर्भवति। अतः कथयति किम्? एवं त्वक्स्रजम् इत्यपि कथं विग्रहः? तत्र त्वक्च स्रक्च इति विग्रहः। अलौकिकविग्रहः कथं? त्वच् सु स्रच् स्रज सु इति जकारान्तत्वम्। अतः अत्रापि त्वच् इत्यस्य चकारस्य कुत्वम्,
अपि च तत्र जकारान्तत्वात् टच प्रत्ययः त्वक् सृज अ त्वक् स्रज सु अं त्वक् स्रजम् इति सिद्ध्यति। समीचीनम्। ततः परे न गत उदाहरणे यदुक्तं खलु किं कुत्वस्य असिद्धत्वात् चवर्गान्तत्वात् टच। तत्र कुत्वं यदि क्रियते तर्हि तस्य सूत्रदृष्टौ चवर्गान्तत्वं न भवति खलु। नाम कुत्वदृष्टौ तस्य चवर्गान्तत्वमेव भवति। कस्य? वाक् त्वच् इत्यस्य। खलु। ततः परं यदि टच कृतः ततः परं तत्र ककारः तु न श्रूयते खलु। सिद्धे उदाहरणे तु ककारः न श्रूयते, सिद्धे उदाहरणे तु कुत्वं न श्रूयते खलु। न वा? एकक्षणम् अधुनैव ज्ञातव्यम् अस्ति। चोः कुः इति सूत्रं किं कथयति चेत् तत्र चवर्गस्य कवर्गादेशः भवति झलि परतः पदान्ते च। झलि परतः पदान्ते पदान्तत्वम् अस्ति। एवं खलु। परन्तु झलपरकत्वं न लभ्यते। कस्मिन्? टचि सति। सत्यम्। टचि सति झलपरकत्वं न लभ्यते। तद् झलपरकत्वं न लभ्यते तर्हि पदान्तत्वम् अपयाति इति वा? सत्यं। यतः पदान्तत्वं तस्य अकारसहितस्य पदत्वं तर्हि परिगण्यते। अतः तत्र चकारश्रवणं भवति। नाम कुत्वं न तिष्ठति वस्तुतः तत्र इत्येव वक्तव्यम्। अन्यथा वाक्त्वकम् इति स्यात्, परन्तु प्रयोगः तु कः अपेक्षितः? वाक्त्वचम् इति प्रयोगः अपेक्षितः वर्तते। वा न वा? अतः द्वितीयस्य वाच त्वच् त्वच् इत्यस्य चकारस्य कुत्वं तत्र चोकोः चोः कु इत्यस्य अप्रवृत्त्या न भवति वा इति एव कथनीयम्। न वा? यथा पदान्त झल् परकत्वं न लभ्यते टचि सति। अतः कृत्वा तत्र कुत्वं न भवति इति वक्तव्यम्। अन्यथा वाक्त्वकम् इति स्यात् खलु। यथा असिद्धत्वं तस्य दृष्टौ, अस्माकं दृष्टौ तु असिद्धत्वं न स्यात्। अतः तस्य प्रवृत्तिरेव न वक्तव्या वस्तुतः। अतः वाच त्वच इत्यत्र पूर्वस्य चकारस्य एव कुत्वं वक्तव्यम्। तर्हि व्याख्यात्रा कथमुक्तं? किं? कुत्वस्य असिद्धत्वात् चवर्गान्तत्वात् टच इति। इति पंक्तिः न युज्यते इति मम भाति। कुत्वं यदि जातमेव ततः परं खलु तस्य असिद्धत्वम् इति उच्यते। कस्य दृष्टौ? टचः दृष्टौ। तर्हि सः ककारस्तु स्थित एव तत्र। अथवा कुत्वं पूर्वमस्ति तस्य असिद्धत्वात् टचः प्रवृत्तेः अनन्तरं तत्र झलपरकत्वं न लभ्यते, पदान्तत्वं चापि न लभ्यते। अतः कृत्वा तत् कुत्वं निवृत्तं भवति इति वा अस्माभिः तत्र समाधानं कर्तव्यम्। तदा चकारः एव लभ्यते। अतः तत्र वाक्त्वचम् इति भवति। परन्तु तत्र पुनः अपि शङ्कायाः अवसरः भवति। कः? नाम प्रत्ययलक्षणत्वं समाश्रित्य पदान्तत्वं लभ्यते खलु। अतः कुत्वं स्यादेव। इत्येतत् तत्र एवमेव समाधातव्यं यत् तत्र टचि सति नाम टच सहितस्य तत्र पदान्तत्वम् अङ्गीकर्तव्यम् खलु। यत् तस्य द्वन्द्वस्य अवयवभूतः सः टच। टचि सति तस्य चकारलाभः न लभ्यते, पदान्ते चकारः न लभ्यते।
टचम यदि परतः पश्यामः तर्हि अग्रे झलपर्कत्वं न लभ्यते, अतः कुत्वं न भवति इत्येव अत्र वक्तव्यम्। अतः एषा पङ्क्तिः किञ्चित् व्याख्यातुः चिन्तनीया भवतु नाम। अस्तु, वयम् अग्रिमे उदाहरणे पृष्टवन्तः आस्म, सद्यः विचारः आगतः बुद्धौ इति कृत्वा भवद्भिः सह तत्र चर्चितम्। एवं त्वक्सृजम् इत्यत्रापि तत्रापि जकारान्तत्वात् त्वक्च स्रक्च इति विग्रहः जकारान्तत्वात् टचि सति त्वक्सृजम्, त्वच इति इत्यस्य चकारस्य पूर्वं विद्यमानस्य पदस्य यः चकारः तस्य तु कुत्वं भवत्येव इति चवर्गान्तस्य उदाहरणद्वयं दत्तम्। द्वन्द्वाच्चो द इदानीं दकारान्तस्य उदाहरणं दीयते। किं? शमी च दृशच्चेति विग्रहः इति उदाहरणम्। अलौकिक विग्रह कथं? शमी अपि च शमीसु दृशत् सु, शमी च दृशत् च तयोः समाहारः इति। शमी वृक्षविशेषः, दृशत् उच्यते पाषाणः, दकारान्तः शब्दः। चार्थे द्वन्द्वः समासः, प्राविभून्यासु लुक्, शमी दृशद् इति। दकारान्तत्वात् अत्र द्वन्द्वात् चोदशहान्तात् समाहारे तेन टच। अतः शमी दृशद् शमी दृशदा सु अम् पूर्वरूपम् शमी दृशदम् इति प्रयोगः सिद्ध्यति। समीचीनम्। चोदश षकारान्तस्य उदाहरणं ददाति अग्रे। किम्? वाक्त्विषम्, वाक् च त्विट् च, षकारान्तः शब्दः प्रथमाविभक्तेः एकवचने त्विट् इति भवति इति विग्रहः, तयोः समाहारः। वाक् अर्थात् वाणी, त्विट् अर्थात् कान्तिः, ओजः। तर्हि अत्र वाक् च त्विट् च अलौकिक विग्रहः कथं? वाच् च वाचसु त्विष् सु, वाच् इत्यत्र चकारस्य कुत्वं वाक् त्विष् इति। षकारान्तत्वात् द्वन्द्वात् चुदशहान्तात् समाहारे इत्यनेन टच प्रत्ययः। अतः वाक् त्विष वाक् त्विषा। कथयति जष्ट्वस्य असिद्धत्वादिति भावः, नाम जष्टुं प्राप्नोति स्म, तस्य प्राप्ते सति असिद्धत्वात् निवृत्तिः भवति, अतः टच भवति इत्यर्थः। एवं पूर्वमपि एवमेव समाधातव्यम्। कुत्वस्य प्राप्तिः भवति, परन्तु असिद्धत्वात् निवृत्तौ सत्यां टचः प्रवृत्त्या तन्न भवति इत्यर्थः। अतः वाक्त्विष वाक्त्विषा सु अम् पूर्वरूपं वाक्त्विषम् इति सिद्ध्यति। अग्रे छत्रोपानहम्, छत्रञ्च उपानच्चेति विग्रहः, हकारान्तस्य उदाहरणं दीयते। तत्र छत्र उपानः इति। सुब्लुकादिकं कृत्वा छत्र उपानः गुणः, छत्रोपानः इति। हान्तात् टच प्रत्ययः, छत्रोपानः सु अम् छत्रोपाहनम् छत्रोपानहम् इति। वृष्टिकाले अयं प्रयोगः पर्याप्ततया कर्तुं शक्यते। कः? छत्रोपानहम्। अस्तु, छत्रोपानहं नाम छत्रस्य उपानहः, उपानहोश्च समाहारः इत्यर्थः। अग्रे प्रत्युदाहरणं पृच्छति। किं? समाहारे किं नाम? समाहारे सति एव अयं टच समाहारः नास्ति। यदि इतरेतरयोगद्वन्द्वः अस्ति तर्हि तु अयं टच न। तर्हि प्रावृच्छरदौ इत्यत्र न भवति। प्राविच्च शरच्च इति विग्रहः। अत्र इतरेतरयोगद्वन्द्वः आश्रितः इति कृत्वा प्राविट् शरद् द तत्र दकारान्तत्वं भवति। अतः दकारान्तत्वादपि तत्र टच न भवति। कुतः? यतः इतरेतरयोगद्वन्द्वः आश्रितः। अयं टच तु समाहारे एव। अतः किं कथयति? इतरेतरयोगद्वन्द्वान्नट्टदिति भावः खलु। प्राविश इति भवति अत्र पूर्वपदं। तत्र षकारस्य स्थाने जष्ट्वेन जष्ट्वादिसन्धिविधानद्वारा ट इति आगच्छति। षकारस्य छत्वं भवति। अतः प्राविच्छरदौ इति
प्रयोगः सिद्ध्यति। यदि समाहारे इति नोक्तं स्यात् तर्हि अत्रापि समासान्तः स्यात् इतरेतर योगे अपि। तथा चेत् अनिष्टता स्यात् इत्यस्ति विशेषः अस्मिन् प्रयोगे। यद्यपि प्राविट् छरद् इत्यत्र इतरेतर योगे यदि इतरेतर योगे अपि यदि टच् स्यात् तर्हि प्राविट् शरद इत्यवस्थायाम् उत्तरपदं शरद् इति अकारान्तत्वं लभ्येत। शरद् इति स्त्रीलिङ्गे भवति। स्त्रीलिङ्गत्वात् तत्र अदन्तत्वात् टाप् स्यात् स्त्रियाम्। तर्हि प्राविट् शरदा, तर्हि द्विवचने प्राविट् शरदे इति अनिष्टः प्रयोगः स्यात् इत्यर्थः। अतः तत्रापि चिन्तनं कर्तुं शक्नुवन्ति भवन्तः। इतरेतरयोगद्वन्द्वान्नट्टजिति भावः मूले उच्यते इति द्वन्द्वसमासप्रकरणम्। व्याख्याता कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां बालमनोरमायां द्वन्द्वसमासनिरूपणम्। एवं खलु इति एतावता द्वन्द्वसमासस्यापि अत्र उपसंहारः भवति। महदिदं कार्यं यदस्माभिः तत्र पाणिनीयव्याकरणस्य मुख्याङ्गभूताः समासाः पठिताः, 4 समासाः पठिताः, क्रमेण पठिताः। तत्र बहवः विषयाः अस्माभिः ज्ञाताः, पठिताः। आवश्यकतानुसारम् अस्माभिः पुनः पठित्वा ज्ञातुं शक्यन्ते, अथवा प्रतिदिनं पारायणादिना बुद्धौ अपि स्थापयितुं शक्यन्ते। समासविधानं तु प्रमुखतया सर्वमपि सम्पन्नम्। समाससंज्ञाविधानं नावशिष्टं वर्तते, परन्तु समाससम्बद्धाः काश्चन व्यवस्थाः विशिष्टाः वर्तन्ते। यथा समासेषु एकशेषव्यवस्था, तदर्थं वयम् अचिरात् अग्रिममेव प्रकरणं पठिष्यामः, एकशेषप्रकरणम्। समीचीनम्। एकशेषप्रकरणानन्तरं पुनः तत्र इतोपि समासे विशेषः कश्चन पठिष्यते अग्रे। तदर्थं सर्वसमासशेषप्रकरणम् इति पठिष्यते। तत्रापि लघु प्रकरणं तद्, परन्तु सन्ति तत्र उपयोगिनः केचन विषयाः। ततः सर्वसमासान्तप्रकरणम्, अवशिष्टाः केचन समासान्ताः विषयाः, प्रत्ययाः, तत्र विशिष्टाः व्यवस्थाः ततः परं पठिष्यन्ते। ततः परम् अलुक् समासप्रकरणम्। अलुक् समासप्रकरणमपि अतीव मुख्यं प्रकरणं भवति। तस्मिन् प्रकरणे महान्तः विचाराः सन्ति। गतानि तत्र अतीव विशिष्टानि रहस्यानि अस्माभिः ज्ञातव्यानि भविष्यन्ति, ज्ञास्यन्ते। ततः सर्वान्ते समासाश्रयविधिप्रकरणं पठिष्यते। अतः इतोपि समासप्रपञ्चः पूर्णतया समाप्तिं न गतः वर्तते। अस्माभिः इतोपि तत्र कटिबद्धैः भाव्यम्, परन्तु अवशिष्टः एषः भागः समासप्रकरणवत्तु सुदीर्घः नास्ति, परन्तु समासप्रकरणाय अतीव उपयोगी भागः एषः वर्तते। तस्यापि स्पष्टीकरणम् अस्माभिः निश्चयेन करिष्यते। अतः श्वः प्रभृति वयम् एकशेषप्रकरणं पठिष्यामः। अद्यतन अस्य पाठस्य अत्रैव उपसंहारं कुर्वन्तः वयम् अत्रैव मङ्गलं कुर्मः। 17 च अयं पाठः, अन्तिमः पाठः द्वन्द्वसमासप्रकरणस्य समाप्तिम् अगात्। भवतु मङ्गलं। मनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।